अथ शब्दानुशासनम् अथ माहेश्वराणि सूत्राणि अ इ उन् ऋलृक् ए ओङ् ऐ औच हयवरट् लण् ञमगणनं जभञ् घडदश ख फ छ ट त छटतौ कपै शससर् हल् इति माहेश्वराणि सूत्राणि। अथ अष्टाध्यायी सूत्रपाठः। अथ चतुर्थाध्याये तृतीयः पादः। अथ चतुर्थाध्याये तृतीयः पादः। अथ चतुर्थाध्याये तृतीयः पादः। युष्मदस्मदोः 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 अन्यतरस्याङ्खै च अन्यतरस्यां खञ्च अन्यतरस्यां खञ्च तस्मिन्नणि च तस्मिन्नणि च युष्माकमस्माकौ युष्माकास्माकौ तव कमामकावेकवचने तव कममकावेकवचने तव कममकावेकवचने अर्थाद्यत् अर्धाद्यत् परावराधमोत्तमपूर्वाच्च परावराधमोत्तमपूर्वाच्च दिक्पूर्वपदार्थै च दिक्पूर्वपदार्थञ्च ग्रामजनपदैकदेशात् ऐठयौ मध्याह्नः असाम्प्रतिके द्विपादनुसमुद्रयै कालाट्ठै श्राद्धे शरदः विभाषारोगातपयोः निशाप्रदोषाभ्यां च श्वसस्तुट् च सन्धिवेलादि ऋतुनक्षत्रेभ्योऽण् प्रावृषएण्यः वर्षाभ्यष्टक् छन्दसि ठञ् वसन्ताच्च हेमन्ताच्च सर्वत्राञ्चतलोपश्च सायञ्चिरं प्राह्णे प्रगेव्ययेभ्यः
प्रगेव्ययेभ्यः प्रगेव्ययेभ्यः ट्युट्युलौ टुट् च ट्युट्युलौ टुच् ट्यु ट्युट्युलौ ट्युट्युलौ shakara is there ट्युट्युलौ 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 तुच्च विभाषा पूर्वाह्नः पराह्नाभ्याम् विभाषा पूर्वाह्नः पराह्नाभ्याम् विभाषा पूर्वाह्नः पराह्नाभ्याम् तत्र जातः प्रावृषष्ठप् प्रावृषष्ठप् संज्ञायां शरदो वि संज्ञायां शरदो वि पूर्वाह्नः पराह्नार्द्रा पूर्वाह्नः मूलप्रदोष अवस्करादुन् क्षम्यताम् अवस्करादुन् मूलप्रदोषावस्कराद्वुन् पथः पन्थ च अमावास्याया वा अच सिन्ध्वपकराभ्यां कन् सिन्ध्वपकराभ्यां कन् अणयौ च स्रविष्ठा फल्गुन्यनुराधा स्वातीतिष्य पुनर्वसु हस्तविशाखा आषाढ़ा बहुलात् लुक् so when you join and tell it will be bahula luk sthananta goshala kharashalat cha वत्सशालाभिजित् अश्वयुक्षतभिषजो वा नक्षत्रेभ्यो बहुलम् कृतलब्धक्रीतकुशलाः प्रायभवः उपजानूपकर्णोपनिवेष्टक संभूते उत्तमम् धन्यवादाः so you can mute yourself Kirtana Bhagini thank you very much for the recitation
इदानीं यः कोऽपि वक्तुम् इच्छति कृपया अन्म्यूट् कृत्वा आरम्भं कुर्वन्तु। नमस्ते महोदय। वदतु सुमति भगिनी। अवश्यं महोदय 7 निमिषाः सन्ति चेत् सम्पूर्णं 3.2 वदामि, नास्ति चेत् 100 आरभ्य। कियत् समयः अस्ति? 3.2 सम्पूर्णं 3.2 वदतु, पश्यामः। 7 निमिषाः महोदय, अधुनैव वक्ष्यामि। अस्तु भगिनी, वदतु भगिनी, चिन्ता नास्ति। कर्मण्यन क्वावामश्च आतोनुपसर्गे कः सुपिस्थः तुन्दशोकयो परिमृजापनुदोः प्रेदाज्ञः समिख्यः गापोष्टक हरतेरणुद्यमने च वयसि च आङिताच्छीये अर्हः स्तम्भकर्णयोरमिजपोः शमिधातो संज्ञायाम् अधिकरणे शेतेः चरेष्ठः भिक्षासेनादायेषु च पुरोग्रतो ग्रेश सर्तेः पूर्वे कर्तरि क्रियो हेतुताच्छील्यानुलोम्येषु दिवा विभानिशा प्रभा भास्करान्तानन्तादि बहुनान्दी किं लिपि लिपि बलि भक्ति कर्तृचित्र क्षेत्र संख्या जङ्घा बाहुहर्यत्तद्धनुररुषु कर्मणि भृतौ न शब्द श्लोक कलह गाथा वैर चाटु सूत्र मंत्र पदेषु स्तंभश कृतोरिन् हरते धृतिनाथयो पशो फले गृहिरात्मं भरिश्च छन्दसि वनसन रक्षिमताम् एजेखश नासिकास्थनयोध्वाधेटोः नाडी मुष्ट्योश्च उदिकूले रुजिवहोः वहाभ्रेलिहः परिमाणे पचः मितनखे च विध्वरुषोस्तुदः असूर्यललाटयो दृशितपोः उग्रं पश्येरं मदपानिं थमाश्च प्रियवशेव दक्षच द्विषत्परयोस्तापेः वाचियमो व्रते सर्वयोर्दारिसहोः सर्वकूलाभृकरीशेषु कषः मेघर्ति भयेषु क्रियः क्षेमप्रियमद्रें च आशिते भुवः करणभावयोः संज्ञायां भृतृवृजिधारि सहितपि दमः गमश्च अन्ताद्यन्ताध्वदूरपार सर्वानन्तेषुडः आशिषिहनः अपि क्लेशतमसोः कुमारशीर्षयोर्निनिः लक्षणे जायापत्योष्ठक अमनुष्यकर्तृके च शक्तौ हस्तिकपाटयोः पाणिघताडघौ शिल्पिनी आढ्य सुभगस्थूल पलित नग्नान्ध प्रियेषु छत्तेष्वच्छो क्रियकरणे क्षुन् कर्तरि भुव कृष्णखोकयो स्पृशोनुदके क्विन् ऋत्विग्दध्रिक्स्रग्दिगुष्णिकञ्चिकृञ्चाञ्च यदादिषु दृशो नालोचने कैञ्च सत्सु द्विष द्रुह दुह युज विदभ्यदच्छिदजिनी राजामुपसर्गे पिक्विप भजोन्मिः छन्दसि सह वहश्च कव्यपुरीशपुरीष्ये शून्यट हव्येनं तप्पादं जनसनखनक्रमगमो विट अदो नन्ये क्रव्ये च दुहकब्घश्च आतो दुहकब्घश्च मन्त्रे श्वेतवः पुरोडाशोन्विन् अवेयजः विजुपे छन्दसि आतो मनिन् क्वनिपश्च अन्येभ्योऽपि दृश्यन्ते क्विच्च स्थक्कच सुप्यजातौ निनिस्ताच्छील्ये कर्मणि उपमाने व्रते बहुलमाभीक्ष्णे मनः आत्ममाने खश्च कर्मणि उपमाने व्रते बहुलमाभीक्ष्णे मनः आत्ममाने खश्च भूते करणे यजः कर्मणि हनः ब्रह्म भ्रूण वृत्रेषु क्विप बहुलं छन्दसि सुकर्म पाप मंत्र पुण्येषु क्रियः सोमे सुयः अग्नौ चेः कर्मण्यज्ञाख्यायां कर्मणीनि विक्रियः दृशे क्वणिप राजनीति क्रियः सहे च सप्तम्यां जनेडः पंचम्यां जातौ उपसर्गे च संज्ञायाम् अनौ कर्मणि अन्येष्वपि दृश्यते निष्ठा सुयजोर्वणिप जीर्यते रतृण छन्दसि लिट लिटक्कानज्वा क्वसश्च भाषायां सदवस श्रुवः उपेयवाननाश्वाननूचानश्च लुङ् अनद्यतनेलम् अभिज्ञावचने लृट् न यदि विभाषा सा काङ्क्षे परोक्षे लिट् हशश्वतो लङ् च प्रश्ने च सन्न काले लक्ष्मे अपरोक्षे च ननो पृष्ठ प्रतिवचने नन्वोर्विभाषा पुरिलुं चास्मे वर्तमाने लट् तटशदृशान चाव प्रथमा समानाधिकरणे संबोधने च लक्षण हेत्वो क्रियायाः तौ सत् पुण्यजोषानन
ताच्छील्य वयो वचन शक्तिषु चानुष इंधार्यो शत्रुकृच्छिणी विशो मित्रे सुयो यज्ञ संयोगे अर्ह प्रशंसायाम् आक्वे तच्छील तद्धर्म तत्साधुकारिषु तृण अलंक्रेण निराक्रेण प्रजनोत्पचोत्पतोन्मद रुच्य पत्रप वृतु वृद्धु सहचर इष्णुच नेश्छन्दसि भुवश्च क्लादिस्थश्च स्नुः रसि गृधि दृशिक्षिपेक्नुः शमित्यष्टाभ्यो घ्यनुन सम्प्रचानुरुधान्यमान्यस परिसृ संसृज परिदेवि संज्वर परिक्षिप परिरट परिवद परिदह परिमोह दुष द्विष द्रुह दुह युजा क्रीड विविच त्यज रज भजाति चरापचरामुषाभ्याहनश्च वौ कशलश कत्थस्रम्भः अपेच लशः प्रेलपसृद्रमथवदवसः निंद हिंस क्लेश खाद विनाश परिक्षिप परिरट परिवादी व्याभाषा सूयोहि देवी कृशोश्चोपसर्गे अनुदा जलन शब्दार्थाद कर्म काद्युच अनुदाते तश्चहलादेः जुचंक्रम्य दंद्रम्य सृगृधि ज्वलश चलशपत पदः कृतमंडार्थेभ्यश्च सुनयः सूददीपदीक्षश्च लशपत पदस्था भूवृषकन हम लशपत पदस्था भूवृषहन कम वृषहन वृषहन कमगम श्रुभ्य उकै जल्प भिक्ष कुट्ट लुंट वृंग शाकन प्रजोरिणिः जिदृक्षि विश्रीन्ममाव्यथाभ्यम परिभू प्रसूभ्यश्च स्पृहि गृहिपति दयि निद्रा तंद्रा श्रद्धाभ्य आलुच दाधेत्सि सदसदुरुः सृघस्य धक मरच भंज भासमिदो घुरच विधि भिदिच्छिदे कुरच इन्नस्ति सर्तिभ्य क्वरप गत्वरश्च जागरूकः यज जप दशायंगः नमिकंपि स्म्यजस कमहिंस दीपोरः सनासंश भिक्षुः बिन्दुरिच्युः क्या छन्दसि आद्रगमहन जन किकिनो लिच्च स्वपितृशोर्णजिंग श्रुवन्दोरारुः भियकृक्लुकनो स्थेश भासपिसकसो वरच यश्च महोदय सम्यक् यश्च यङः भासपिसकसो वरच यश्च यङः भ्राज भास धुर्विद्युतो जिप्रु जुग्रावस्तु अक्विप अन्येभ्योऽपि दृश्यन्ते भुवसंज्ञान्तरयोः विप्रसंभ्योऽध्वसंज्ञाया धक् कर्म निष्ठ्रन् दाम्नि ससयुयुजसि च मिहपत दशनः करणे हलसूकरयो पुवः अर्तिलूधूसु खनसहचर इत्रः भुवसंज्ञायां कर्तरि चर्षि देवतयोः नीतक्तः मतिबुद्धिपूजार्थेभ्यश्च कर्मणि दिवापू सर्वसत्सु बहुलमन्येष्वपि नन्वो शमिति भञ्ज भासत कर्मण्यष्टौ इति पाणिनीय सूत्रपाठे तृतीय अध्याये द्वितीय पाद। वेरी गुड, उत्तमं, सम्यक् उक्तं सुमति भगिन्या, सम्यक् उक्तं। भवती पुस्तकम् अदृष्ट्वा उक्तवती इति चिन्तयामि। हाँ, अदृष्ट्वा एव, किन्तु मध्ये द्वित्रिवारं दृष्टं, यदा स्थगितं जातम्। हाँ, चिन्ता नास्ति, पुस्तकम् अदृष्ट्वा एव वक्तव्यं, प्रथमनियमः। अस्तु, इदानीं अद्य अत्र कक्षां समापयामः, यतोहि तत्र अन्य कक्षा अस्ति, तत् go to meeting मध्ये व्योमा कृते 5:30 there is one more class, that is why we have to stop. Ashtadhyayi class is 5 to 5:25. We can go up to 5:30 on other days. On Tuesday and Thursday, I think we have to end exactly at 5:25. So कृपया क्षम्यतां, ये वक्तुम् इच्छन्ति श्वः वदामः. I think we are enjoying this tool where we are seeing each other. Let us continue this tool for 2 more this week, and then I will take the feedback from all of you. At least we know that Subhati Bhagini is there, somebody Kalyani is there, Vaishnavi is there, Kirtana is there. Our Vedic scholars, Parankushars, Raghava Sundara, and Aniruddha, they are also there. So seeing them only gives us strength.
So let us continue with this tool for some time. There may be some difficulty for you, but still I think you should remember this link. Tomorrow also somebody will remind you if in case you forget and you go to the old link. But day after tomorrow, that old link will never work because we are going to cancel that. After this week, we will cancel that webinar. Now we will only be doing through this link. येनाक्षर समाम्नायम् अधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः. नमस्कारः. पराङ्कुशः राघवसुन्दरः श्वः पृच्छामि भवन्तम्. Andrew Mahodaya, कथमस्ति भवान्? सम्यक् अस्ति वा? Sir, but we got the mail only for the old link today, not for the new link. New link, you will not get a mail. You should only come through this that mail, that original you should come to GoToMeeting and put the meeting ID as 672254893. Just go to GoToMeeting and put this meeting ID and enter the class. That's all. Okay, 672254893. Mail will not come. For GoToMeeting, mail will not come. धन्यवाद.